आरम्भं करोतु रुक्मिणी महोदय। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। नमस्ते भानु महोदय। धन्यवादः महोदय। नमस्ते महोदय। नमस्ते। अस्तु, पूर्वतनसप्ताहस्य गृहकार्ये एकः दोषः उत्तरपत्रे मया क्रियते। अत्र प्रश्नः अस्ति, दर्शयामि। अत्र प्रश्नः अस्ति एवं, तस्य समाधानं किम्? महोदय, आरूढा कविताशाखः आरूढा कविताशाखा इति अत्र समस्तपदं यथा भवति आरूढकविताशाखं वाल्मीकिम् इति आगच्छति। आरूढा तत्र कविताशाखा येन सह। वदतु। पूर्वपदस्य पुल्लिङ्गवत् भवति। अनन्तरम् उत्तरपदस्य त्रिषु लिङ्गेषु अपि भवितुम् अर्हति। अत्र ह्रस्वत्वम् आगच्छति। उत्तरपदस्य ह्रस्वत्वम् आगच्छति। आकारान्तं यदि उत्तरपदम् आकारान्तं स्त्रीलिङ्गम् अस्ति चेत् तस्य ह्रस्वत्वम् आगच्छति। कविताशाख, आरूढ कविताशाख इति प्रातिपदिकं भवति। समस्तपदस्य प्रातिपदिकम् आरूढ कविताशाख इति भवति। अत्र वाल्मीकिः इति पुल्लिङ्गपदमस्ति, अतः आरूढशाखः। आरूढा कविताशाखा येन सह। अत्र द्वितीया विभक्तौ अस्ति, अतः किं कर्तव्यम्? तम् इति योजनीयम्। मया उत्तरपत्रे आरूढकविताशाखाम् इति लिखितमस्ति, तत्तु दोषमस्ति। आरूढकविताशाखम् इति भवति। अवगतं वा सर्वेभ्यः? Avagata Mahodaya, I thought we discussed this because I had asked you this question. Email. आमां तत्र उक्तवन्तः, गृहकार्यस्य उत्तरपत्रे मया आरूढशाखाम् इति लिखितमस्ति, अतः एव अहम् अत्र वदामि। So that the Pradipadikam प्रातिपदिकम् is आरूढ कविताशाखा। Okay. You know, I was under the impression that for the Strilinga padas, the Pratipadikam itself is like
the three, there is a three pratyaya. तत् सत्यं सत्यं गतवारमपि वयं Yeah, सत्यम् एतत्तु पुल्लिङ्गे नपुंसकलिङ्गे अस्ति स्त्रीलिङ्गे शाखा एव प्रातिपदिकम् अस्ति but atra shakha iti स्वीकरणीयं वा? न श्रुतं पुनः वदतु अत्र शाखा iti स्वीकृतं. Why is that what you're saying? I mean, instead of shakha, since that is the pradipadikam for the strilingam, couldn't we say arudha kavitash? Okay. Okay, I know I'm still. Is this the same rule for all strilinga padas? आं महोदय गतवारमपि एतत् चर्चां कृतवन्तः Yeah. Okay. एकवारं पुनः सर्वाणि उदाहरणानि पश्यतु अवगच्छति महोदय मम प्रश्नः वर्तते वदतु महोदय तत्र वाल्मीकिकविना यथा लिखितं श्लोकं लिखितम् अस्ति तत्र आरूढकविताशाखां वन्दे वाल्मीकिकोकिलम् इति अस्ति अतः कोकिलम् इति पदं तत्र आगच्छति इति कारणात् शाखां वन्दे वाल्मीकिकोकिलं भवति परन्तु मम प्रश्नः कोकिलाम् इति एव आगन्तव्यं किल कोकिलं तद् कथं भवति तत् कोकिलः इति पदं वा तत्र आरूढा नास्ति श्लोके तु आरुह्य इति अस्ति सत्यम् आरुह्य तदपि तत्र समासः नास्ति आरुह्य कविता परन्तु अपि आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् इति आगच्छति किल कोकिलः अस्तु अस्तु अन्ये प्रश्नाः सन्देहाः सन्ति वा गृहकार्यस्य विषये नो चेत् गतसप्ताहस्य विषये महोदय वदतु एकः प्रश्नः for me is adhita vidhe is it the alpa prana vidhe or maha prana vidhe adhita vidhe va vidya va with it the prashna patram says adhita vidhe प्रश्न पत्र संख्या किम the sankhya dve the second part ना प्रश्न पत्र से संख्या कहा the last one 12 I think it's 12 or 13 the last one 13 no 14 अत्र कुत्र अस्ति in a vigraha vakyam likatu that part adhita vidhe is that vidye क्षम्यतां टङ्कण दोषः अस्ति तत्र okay now it's clear and then the next and then what is the next one the next question Vashyavanikaha Vanikaha iti kaha artah one who can speak well okay one who speaks Vanikaha so pradipadikam will be Vanika now you have to derive what no I won't tell you that you have to derive that okay not Vanikaha no we are not talking about a trader okay धन्यवाद अतः एव सम्पूर्णं वाक्यं दत्तम् अस्ति अत्र कृपया yes
Now I got it now. Okay. अन्ये प्रश्नाः सन्देहाः सन्ति वा? न महोदय। अस्तु, अद्य किञ्चित् अग्रे सरामः। वयम् इतः पूर्वं समानाधिकरणबहुव्रीहि इत्यस्य विषये दृष्टवन्तः। अद्य अन्यः प्रभेदः अस्ति बहुव्रीहौ, व्यधिकरणबहुव्रीहिः इति। एतत् पश्यामः। तस्मात् पूर्वम् एकवारं पुनरवलोकनं कुर्मः। समानाधिकरणबहुव्रीहौ विग्रहवाक्ये पूर्व उत्तरपदयोः प्रथमा विभक्त्यन्तं भवति। पूर्व उत्तरपदयोः विशेष्य विशेषणभावः अपि भवति। यच्छब्दस्य भिन्न भिन्न विभक्तिः भवति विग्रहवाक्ये। यथा समस्तपदम् अन्यपदस्य विशेषणं भवति, एवमेव समस्तपदे अपि पूर्वपदम् उत्तरपदस्य विशेषणं भवति। उत्तरपदं विशेष्यम् अस्ति। यथा नीलकण्ठ, नील इति कण्ठस्य विशेषणम् अस्ति। तेषां योजनेन नीलकण्ठः इति आगच्छति। नीलकण्ठः इति अन्यं पदं शिवः इति पदं पदस्य विषये अस्ति। अतः नीलकण्ठः इति शिवः इत्यस्य विशेषणम् अस्ति। एतत्तु विग्रहवाक्यस्य लेखनं वयं बहुवारं चर्चितवन्तः। बहुव्रीहि समासस्य प्रभेदाः के इति वयम् एकवारम् उक्तवन्तः, दृष्टवन्तः। प्राथमिकतया 9 प्रभेदाः सन्ति। सामान्य क्षम्यतां, द्वौ प्रभेदौ स्तः। सामान्य अथवा समानाधिकरण विशेषः। सामान्य बहुव्रीहौ षोडश प्रभेदाः सन्ति। वयम् एतत् सर्वं दृष्टवन्तः। विशेष बहुव्रीहि समासे 9 प्रभेदाः सन्ति। प्रथमः प्रभेदः अस्ति व्यधिकरण। का पठति? हर्ष महोदय, कृपया पठतु। आं महोदय। व्यधिकरण बहुव्रीहिः चक्रपाणिः कृष्णः शिशुपालं मारयति। चक्रपाणिः चक्रं पाणौ यस्य सः। अत्रापि कृष्णः अस्ति, चक्रपाणिः अस्ति। चक्रपाणिः इति समस्तपदमस्ति। चक्रपाणिः इति कृष्णम् इति सूचयति। अन्यपदम् अन्यपदस्य विषये अत्रापि अस्ति। चक्रपाणिः कृष्णः शिशुपालं मारयति। चक्रपाणिः इत्यस्य विग्रहवाक्यमस्ति चक्रं पाणौ यस्य सः। इत्युक्ते किं महोदय? यस्य हस्ते चक्रः अस्ति सः। चक्रम् अस्ति सः। रामु महोदय, कृपया पठतु। गाण्डीवहस्तः अर्जुनः युद्धरङ्गे बन्धून् दृष्ट्वा विचलति। अत्रापि गाण्डीवहस्तः इति एकं विशेषणमस्ति। अर्जुनस्य विशेषणमस्ति। तदपि समस्तपदमस्ति। तस्य विग्रहवाक्यं पठतु। गाण्डीवः हस्ते यस्य सः। अर्थः कः महोदय? गाण्डीवं यस्य हस्ते अस्ति सः। गाण्डीवं न गाण्डीवः, पुल्लिङ्गपदम् अस्ति। ओके, गाण्डीवः यस्य हस्ते अस्ति।
उत्तमं। प्रशान्त् महोदय। आं महोदय। चन्द्रमौलिः शिवः कैलासे वसति। पुनः पठतु। चन्द्रमौलिः शिवः कैलासे वसति। कैलासे न कैलासे, एकमेव पदम्। कैलासे वसति। चन्द्रमौलिः चन्द्र शिवः कैलासे वसति। पठतु। चन्द्रमौलिः चन्द्रः मौलौ यस्य सः। अत्रापि शिवस्य शिवः इति पदस्य चन्द्रमौलिः इति विशेषणमस्ति। तस्य विग्रहवाक्यं चन्द्रः मौलौ यस्य सः इति अस्ति। अर्थः कः महोदय? न जानामि। चन्द्रः जानाति किल? चन्द्र आं महोदय। मौली इत्युक्ते कोऽपि जानाति वा? शिरः किल? शिरः दारः। शिरः। शिरः। So Prashant Mahodaya, Atra Chandra and Shiva, what is the relationship? Just by that you could have guessed this, no? आं महोदय। यस्य शिरसि चन्द्रः अस्ति, यस्य मौलौ चन्द्रः अस्ति, सः चन्द्रमौलिः। भानुमहोदय, वदतु। अत्र अहं न अवबोधं बोधामि। Why did we write Maulau, like, and here also like Chakram Panau? This aham na janami. पाणौ विभक्तिः कः? द्वौ like न two. अत्र पश्यतु, हस्ते। हस्ते सप्तमी। सप्तमी। चक्रं कुत्र अस्ति? चक्रं अंगुलिके हस्ते। अस्तु। पाणिः पाणी पाणयः। सो दिस इज नॉट द्विवचन। पाणौ सप्तमी विभक्ति एतदपि। मौली इति ईकारान्तं पदमस्ति। मौलौ सप्तमी विभक्ति एकवचनम्। आं महोदय, धन्यवादः। उत्तमः प्रश्नः। अत्र सर्वत्र पश्यन्तु, पूर्वपदस्य विभक्तिः कः? का? चन्द्रः। पूर्वपदम् अत्र चक्र, गाण्डीव, चन्द्र, एतत् सर्वं सर्वस्य का विभक्तिः? चन्द्रः पुल्लिङ्ग्। सर्वं। I am not asking just the linga, right? Vibhakti. What else goes into a vibhakti? Prathama vibhakti. Vachanam api vaktavyam. एकवचनं। पुल्लिंग प्रथमा विभक्ति एकवचनम्। अत्र अत्र गाण्डीवः पुल्लिंग प्रथमा एकवचन। ये अत्र पुल्लिंग प्रथमा पुल्लिंग न नपुंसकलिंग प्रथमा नपुंसकलिंग। यस, नपुंसकलिंग एकवचन। सत्यं। पूर्वपदम् क्षम्यतां, प्रथमा विभक्तौ अस्ति। उत्तरपदं तु सप्तमी विभक्त्याम् अस्ति। समानाधिकरण बहुव्रीहौ पूर्वपदमपि प्रथमा विभक्त्याम्, उत्तरपदमपि प्रथमा विभक्त्याम्। अत्र प्रथमा विभक्ति सप्तमी विभक्ति द्वयोरस्ति। अतः एव तस्य नाम व्यधिकरण। समानाधिकरण, तस्य अर्थः कः? समानाधिकरण, समान अधिकरण, समान विभक्तिः। व्यधिकरण, वि अधिकरण, समान अधिकरण, वि अधिकरण, भिन्न विभक्तिः।
प्रथमा विभक्ति सप्तमी विभक्ति, अतः एव तस्य नाम व्यधिकरण बहुव्रीहिः अस्ति। नमस्ते महोदय। वदतु राजश्री महोदय। I missed some portion because of some network issue. Could you Ah. just? अग्रे अग्रे वदामि, अग्रे स्लैड् मध्ये अपि अस्ति, यद् मया उक्तम् अग्रे स्लैड् मध्ये अपि अस्ति, पुनः वदामि। अत्र पश्यतु, समस्तपदस्य अन्यपदस्य विशेषणभावः अस्ति किल। शिवः इत्यस्य विशेषणं चन्द्रमाहुलिः, अर्जुनस्य विशेषणः गाण्डीवहस्तः, कृष्णः इत्यस्य विशेषणः चक्रपाणिः। सो जस्ट लाइक इन समानाधिकरण अत्रापि क्षम्यतां, समस्तपदस्य अन्यपदस्य विशेषणभावः अस्ति। चक्रं पाणौ अत्र विशेषणभावः अस्ति वा? गाण्डीवः हस्ते, चन्द्रः मौलौ। No, no, no. किमर्थम्? It's it's लिङ्गं locative. समानं भवितुं It's showing the भवितव्यं location. किल? विभक्तेः भिन्नत्वम् अस्ति। यद् यदि लिङ्गं, यद् विशेषण वचनं, या च विशेष्यं विभक्ति। न सम्यक् श्रूयते रामनारायण महोदय। यल्लिङ्गं यद्वचनं या च विभक्तिः, तल्लिङ्गं तद्वचनं ता च विभक्तिः। सत्यं सत्यम्। अत्र विभक्तेः भेदः अस्ति, अतः विशेषणभावः नास्ति। सो दट इज द मेन डिफरेंस बिटवीन समानाधिकरण एंड व्यधिकरण। सो इफ यू सी समस्तपदम एंड अन्यपदम with a विशेषण bhava, and if you are not sure if it is samanadhikarana or vyadhikarana, look at the vibhakti of the purva padam and uttara padam. If they are the same and in prathama vibhakti samanadhikarana, no chet vyadhikarana. उत्तरपदस्य विभक्तिः सप्तमी एव in this तिष्ठतु अग्रे वदामि। Okay. राजश्री महोदय भवती पठतु, मया यदुक्तम् अवगच्छति सा। व्यधिकरणं विग्रहवाक्ये पूर्वोत्तरपदयोः भिन्नविभक्तिः। प्रथमान्तं सप्तम्यन्तं, प्रथमान्तं उत्तर पूर्वपदं प्रथमान्तं, उत्तरपदं सप्तम्यन्तम्। उत्तरपदं सामान्यतः अवयववाचकम्। अवयववाचकम् इत्युक्ते denotes a part. अवयवं सत्यं, यूजुअली a body part or some other part, सत्यम्। अत्र पश्यन्तु, पाणिः, हस्तः, मौली, एतत् सर्वम् अवयव, पार्ट्स् ऑफ द ह्यूमन बॉडी। सो साधारणतया उत्तरपदम् अवयववाचकं भवति। अग्रे अपि पठतु। विग्रहवाक्ये पूर्वपदं प्रथमा विभक्त्यां, कदाचित् सप्तमी विभक्त्याम्। अत्र सर्वत्र त्रिषु वाक्येषु पूर्वपदं प्रथमा विभक्त्याम् अस्ति। अग्रे अहम् उदाहरणानि दर्शयामि यत्र पूर्वपदं सप्तमी विभक्त्याम् अस्ति, परन्तु साधारणतया पूर्वपदं प्रथमा विभक्त्याम् अस्ति। उत्तरपदं सप्तमी विभक्त्यां, यद् शब्दस्य साधारणतया षष्ठी विभक्तिः। पठतु। चक्रपाणिः, अत्र चक्रं प्रथमा विभक्तौ अस्ति। पाणौ सप्तम्यां विभक्त्याम् अस्ति। यस्य षष्ठी विभक्ति विष्णुः। चक्रपाणिः इत्युक्ते विष्णुः, नो चेत् कृष्णः, कोऽपि।
एवमेव गाण्डीवहस्तः अत्रापि प्रथमा पूर्वपदम् उत्तरपदं यत् शब्दं एतत् सर्वं दृश्यते महोदय हम्म। so पूर्वपदं कदाचित् सप्तमी विभक्त्यां इति चेत् समानाधिकरण If you can just wait for 1 more second, Mahoday, please wait. Okay. पठतु राजश्री महोदय। गाण्डीवहस्तः गाण्डीवः प्रथमा विभक्त्यां हस्ते सप्तम्यां विभक्त्यां यस्य षष्ठी एवमेव चन्द्रमौलिः अपि अस्ति अग्रे पठतु कदाचित् पूर्वपदं सप्तम्यन्तं भवति उत्तरपदं प्रथमान्तं भवति यत्र पूर्वपदं सप्तमी विभक्त्यां भवति तदा उत्तरपदं प्रथमा विभक्त्यां भवति उल्टा ऑपोजिट उदाहरणं पठतु अत्र बालनेत्रं बाले सप्तमी विभक्ति अस्ति नेत्रं प्रथमा विभक्ति यस्य सः भाले नेत्रं यस्य सः भाले इत्युक्ते बाले नेत्रं कस्य नेत्रं शिवस्य नेत्रम् एकं नेत्रं कुत्र अस्ति तृतीयं नयनं कुत्र अस्ति शिवस्य ललाटं ललाटे भाले फाले all three are the same भाले भाले ललाटे all three are भाले फाले ललाटे Kapale also comes. किं नर Kapalam. Kapale. Kapalam means skull, no? No. Kapalam means head also. No. Atra, this is forehead, specifically forehead. Lalata. Lalata. So, when the Purvapada is in Saptami, then the Vibhakti gets reversed. Uttarapadam becomes Prathama Vibhakti. Avagatam yatat sarvam? अस्तु महोदय रुक्मिणी महोदय प्रश्नः अस्ति वा महोदय मम प्रश्नः वर्तते अधुना पृच्छामि वा इति न मन्ये परन्तु पृच्छामि भवान् वदतु तोलनार्थं समानाधिबहुव्रीहौ तत्र हस्तामलकः इति पदमस्ति इत्युक्ते हस्ते आमलकं यस्य सः इति व्यधिकरणे भवति परन्तु कदाचित् सप्तम्यर्थ बहुव्रीहौ एकं पदं स्वीकुर्मश्चेत् उद्धृतजलं तादृशं किमपि सप्तमी बहुव्रीहौ किमपि अस्ति चेत् तत्र अर्थभेदः किमपि भवति वा अतः गाण्डीव हस्तः गाण्डीवः हस्तः यस्मिन् सः इति न लिखितुं शक्नुमः वा इति मम प्रश्नः अस्तु गाण्डीवः हस्तः इत्युक्ते किम् अर्जुन गाण्डीवः हस्ते यस्य सः इति व्यधिकरणे वयं लिखामः किल तत्र अर्थरीत्या मम प्रश्नः अस्ति तादृश किमपि नियमः कोऽपि अस्ति वा इति किमर्थं चेत् गाण्डीवः हस्तः यस्मिन् सः इत्यपि सप्तमी समानाधिकरण बहुव्रीहौ लिखितुं शक्नुमः किल कथं गाण्डीव न आगच्छति वा न समानाधिकरणं will be both will be in prathama vibhakti गाण्डीवः हस्तः यस्मिन् सः हस्ते will not come यस्मिन् आगच्छति किल yasmin can come but both I'm sorry I can't switch on video because of internet I thought vigraha vakya in samanadhikaranam both the gandiva hastah both the words will be in prathama vibhakti
Only Satyam. yasmin yad shabda will be different vibhakti. Here, the second uttarapadam itself is in saptami vibhakti. तद् Satyam. मया अवगतं Hmm. मया तत् अवगतं किमर्थं तादृशं नास्ति इति मम प्रश्नः तद् न साधु नास्ति वा इति मम प्रश्नः तदेव प्रश्नः अवगतं महोदय परन्तु गाण्डीवः हस्तः यस्मिन् इत्युक्ते किं कथं न आगच्छति वा न तदपि न तदेव मम how तदेव how ममापि भ्रमः चलति गाण्डीवः हस्तः यस्मिन् सः प्रायः नास्ति तस्य अर्थः न भासते सत्यं वी- सत्यं वीराः पुरुषाः यस्मिन् सः वीरपुरुषः ग्रामः तत्र सप्तमी समानाधिकरण बहुव्रीहि अस्ति वीराः पुरुषाः वीराः इति विशेषणमस्ति पुरुषाः इत्यस्य अत्र गाण्डीवः इति हस्तस्य विशेषणं नास्ति किल so in samanadhikarana that is a specialty prathama purvapada and uttarapada have the visheshana bhava so gandiva and hasta they don't have the visheshana अस्तु अधुना अवगतम् अस्तु अन्ये प्रश्नाः सन्ति वा अत्र अग्रे पश्यामः कस्य क्रमः अस्ति गायत्री महोदय भवती पठतु अस्तु रोहिणी विशालं पठतु गायत्री महोदय पठतु विशालं मित्रं सर्वान् आकर्षयति विशालाक्षं मित्रं सर्वान् आकर्षयति why did you jump to the third vakyam we just started this ओके रमिता महोदय लिङ्गं त्रिषु लिङ्गेषु विशालाक्षः बालकः नृत्याभिनयं करोति अत्र विशालाक्षः इत्यस्य विग्रहवाक्यं किम् विशालाक्षः अत्र दीयते एतत् पठतु विशाले आक्षिणी यस्य सः विशाले आक्षिणी यस्य सः अक्षिणी न अक्षिणी अक्षिणी विशाले अक्षिणी यस्य सः अर्थः कः What is the meaning for Akshini Mahodaya? अहमेव पृच्छामि Then eyes. विशालाक्षी इत्युक्ते किम् Vishalakshi is eyes. विशालं very broad eyes रामनारायण महोदय मीनाक्षी yeah एतत् तु eyes like समानाधिकरणं किल महोदय एतत् तु समानाधिकरणं किल तत्र विशाले अक्षिणी इत्यस्य विशेषणमस्ति विशाला विशाले विशालाः इति किल अक्षिणी द्वौ द्वे स्तः अतः अक्षिणी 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 इति साधु अस्ति पदं परन्तु विशाले इति स्त्रीलिङ्गस्य विशाला विशाले विशालाः इति आगच्छति किल सीता सीते सीताः इत्युक्ते तादृशं तद् सदृशं तत् सदृशम् अतः विशाले अक्षिणी समानाधिकरणे एव तद् आगच्छति किल गृहकार्ये अपि अस्ति एतद् पदं सत्यं मया दोषः कृतः अत्र so this should be in saptami this is not saptami satyam
Yeah. Prathama vibhakti. Astu. But the point is both त्रिषु लिङ्गेषु वर्तते, त्रिषु वचनेषु अपि वर्तते. अहम् अनन्तरं Vishale akshiniyoho. No, Mahodaya, this has to be in Saptami. Please let me finish. So the point here is Linga and Vachana, Trishu Lingeshu, Trishu Vachaneshu, Vyadikarana Bahuvrihi Bhavati. Udaharanam atra yaddiyate tat sarvam Samanadhikaran Bahuvrihasya udaharanam asti Bahuvrih. Aham anantaram shuddham karomi, kshamyatam. So the udaharanas are taken from the wrong place. I don't think I changed the udaharanas. Kshamyatam. Mahodaya, atah Vishale, no, Vishala Agni Akshniyoho, right? Akshniyoho. Dvivachanam. Akshi, Akshini, Akshini. Yeah. Sakalinga. Saptami vibhakti dvivachanam. No, it cannot be Saptami Vibhakti. No, this is describing the eyes. It is saying one whose eyes are very broad. So the breadth is It not cannot come. in the eyes, right? So that is why I'm saying these examples are wrong. Okay, Mahodaya. Kshamyatam. Dhanyavadah, Ram Narayan Mahodaya. गृहकार्ये एव अस्ति, अतः एव मया ज्ञातम्. When you copy paste and you don't have a proofreader, this is what happens. Astu. In a banking system, there is a system called 4 eyes theory. 4 eyes theory means every voucher has to be vouched by another person, whether who is I don't have anybody to vouch what I write. You people are the ones vouching. Same thing which happens to me also when I transcribe. Astu. Anantaram shuddhim karomi. Abhyasan kurmah. It doesn't matter. Rohini Mahodaya. Samasta padam lekhaniyam atra. Gada panau yasya saha. Samasta padam kim bhavati? Gada pani. Gada. Chakram panau yasya saha chakrapanihi. So Gada pani. Panihi. Panina panihi. Gada panihi. Gada panihi bhimaha yudhishthirasya anujaha. Chakram panau yasya saha chakrapanihi. Gada panau yasya saha gada panihi. Uttama. Madhumati Mahodaya. Madhumati Mahodaya asti va? Nasti. Rukmini Mahodaya. Visham kanthe yasya saha Vishakantha Shivaha Garalam Pitavan. Uttamam. Vishakantha Visham kanthe yasya saha. Ram Narayan Mahodaya. Padmam nabhau yasya saha padmanabha. Padmanabha. Padmanabhihi ityapi rupam asti. Astu. Oh. Rajashri Mahodaya. Urnam nabhau yasya saha urnanabha. Urnanabha urnanabhihi. Ityukte kim? Na janami Mahodaya. Yasya nabhau urnam asti. Threads or the ability to make the thread. Tasya
नाभौ अस्ति. सो Okay. स्पैडर् इत्यस्य Spiders. पर्यायपदानि अपि सन्ति. जालिका, लूता इति. This is a famous example in the Upanishads. किमस्ति तत्र? Yatornanavi srinute jekhute cha. It comes in Mundaka Upanishad something. What is How the Upanishad, sorry, this thing, sorry, Urna creates the thread on its own and eats it up itself. Like that, the world product is not something out of it, it is its own product. They have Satyam. come from, so that is how creation has happened. So this is used to explain the creation. It comes in Mandukya also. अस्तु. ऊर्णनाभिः. अस्तु. हर्ष महोदय. तन्तुः नाभौ यस्य सः तन्तुनाभः और तन्तुनाभिः. उत्तमम्. एतदपि ऊर्णनाभस्य पर्यायपदम्. एतदपि स्पैडर् एव अस्ति. तन्तुनाभः, ऊर्णनाभः, एतत् सर्वं स्पैडर् अस्ति. रुक्मिणी महोदय. क्षम्यतां प्रशान्त महोदय. शस्त्रं पाणौ येषां ते. शस्त्र पाणिः. पाणौ येषाम् अस्ति. येषां, यस्य न येषां, बहुवचनं. पाणिः एकवचनं, बहुवचनं किम्? पाणः. कोऽपि जानाति वा? पाणिनः. पाणयः. पाणयः. पाणिन्. पाणिन्, पाणि, पाणयः. पाणिः. पाणिनौ. पाणिन्, पाणि, पाणिनौ. एवं न. पाणिः, पाणी, पाणयः. मतिः, मतिः, मतयः. क्षम्यतां. हरिः, हरी, हरयः. एवं हरिवत्. शस्त्रपाणयः योधाः. अर्थः कः महोदय? प्रशान्त महोदय. न जानामि. शस्त्रं. व्हाट इज शस्त्रं? Shastra is the, yes, Shastra is clear, but हिंदी भाषा वदतु, आंग्ल भाषा. like अस्त्र. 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 पाणिः इत्युक्ते पाणि. Shastra in the in the finger. You can hand. Those whose hands have weapons. Shastra पाणयः. Those. Okay. Yodha. सप्तमी. सप्तमी करोतु. न श्रूयते रुक्मिणी महोदय. ओके. कपिः ध्वजे यस्य सः कपिध्वजः अर्जुनः. उत्तमं. कपिध्वजः अर्जुनः. रोहिणी महोदय. वीणापाणौ यस्य सः वीणापाणि. पाणि वा? वीणापाणिः. पाणिः यस्य अस्ति किल? आम् आम्. वीणापाणिः. कस्य हस्ते वीणा अस्ति? नारद. नारदः.
वीणायाः नाम किम्? महती महती। उत्तमम्। तत्र सरस्वत्याः सरस्वत्याः अपि वीणा अस्ति। अपरमेव नाम वीणापाणि। सरस्वत्याः वीणायाः नाम किम्? Not Vallaki. Vallaki is Ambal's Veena. Vallaki, no. अहमपि न स्मरामि, कोऽपि स्मरति वा? Vallaki Mahodaya. अहं प्रायः अहं न सम्यक् स्मरामि। अस्तु, अग्रे पश्यामः। महोदय परन्तु प्रश्नः वीणापाणौ यस्याः सा इत्युक्ते वीणापाणी इति आगच्छति वा? तदेव महोदयाः प्रश्नः इति मन्ये। सरस्वत्याः वीणापाणी सत्यम्। वीणापाणी वा? ईकारान्त स्त्रीलिङ्गम्। राजश्री महोदय। परशुः हस्ते यस्य सः परशुहस्तः। कः परशुहस्तः? परशुरामः। परशुरामः। परशुः इत्युक्ते एक्स्। बलरामः अपि संस्कृते पर्यायपदं किं परशु इत्यस्य? कुठारः। कुठारः। पुनः वदतु महोदय। कुठारः। कुठारः। कुठार। तत्र कोविदपुस्तकस्य एकस्मिन् सुभाषितायाम् अस्ति। ओ कुठारः। अस्तु, धन्यवादः। अस्तु, अग्रिमम् अभ्यासं कुर्मः। We'll do from the start. रुक्मिणी महोदय। वीणापाणि सरस्वती विद्यां ददाति। वीणापाणौ यस्याः सा सरस्वती। उत्तमं। प्रशांत महोदय। one minute, okay. कोदण्डपाणिः रामः रावणं हतवान्। कोदण्डा पाणौ येन सह येन by no येन say like from that he was killed or by no. This is the Visheshanam for Rama, so this is Prathama Vibhakti. Okay, sorry. Yasya saha. Yasya saha. Kodandaha Panau Yasya saha. In whose hand Kodandaha is there. So Rama's chapa is called Kodandaha. Bo. Ram Narayan Mahodaya. आयुधपाणयः। आयुधं पाणौ येषां ते। आयुधानि इत्यपि वक्तुं शक्यते। रोहिणी महोदय। मोदकहस्तः गणेशः मां पालय। मोदकः मोदकम् इस् नपुंसकलिङ्गम्।
मोदकं हस्ते यस्य सः मोदकं हस्ते यस्य सः यस्य सः Uttamam. So if you look at all the Vigraha Vakyas, you should see a pattern, right? So the Yad Shabda, as we said, is in Saptami, Shashti Vibhakti. So these Vigraha Vakyas are very easy to write. Rajashri Mahoday. Kamalahastha Lakshmihi Aishwaryam Dadati. Kamalam Haste. No. Hastam. Hastah. Hasta is like Uttarapadam Saptami Vibhaktyam. Kamalam Haste. Hastah iti Pullinga Shabdam. Satyam. Kamale Haste Yasyaha Sa. No. You are making it more complicated than it need to. No, Kamalam Haste Yasyaha Sa. Kamalam Haste Yasyaha Sa. So there is no Visheshana Vishesha Bhava between the Purvapada and the Uttarapada. So that is what we said. Because the Vibhakti is different, so they cannot be Vishesha Visheshana Bhava. Astu Mahodaya. Vadatu Mahodaya. Yasya Yeshamapi Shashti Vibhakti eva. So they're all Shashti Vibhakta, not in Saptami. Okay. Okay. Saptami is for the Vigraha, not Vigraha, but for the Purva. Okay. Purvapadam Prathama Vibhakti, Uttarapadam Saptami Vibhakti, Yad Shabdam Sadharanataya Shashti Vibhakti. Okay. And is this the niyama, nityam niyama? Is this niyama nityam for this samasa? Nitya means? Is this combination fixed, or there should be some for other vibhaktis too, right? So atra pashyatu nitya na kadachit purvapadam saptami vibhaktyam bhavati uttarapadam tada prathamantam bhavati. But the combination, either prathama saptami or saptami prathama, such that combination. Vyadhikarane evam bhavati. Vyadhikarana bahuvrihau evam bhavati. So, okay. So, vadatu prashnaha kaha tatra. I'm trying to see whether could you have a prathama vibhakti shashti vibhakti combination in the purva uttarapada yoho? Then that will not be vyadhikarana. Usually prathama and saptami. Okay. If it is prathama and shashti, then it will be samadar prayaha samadar samasa. Okay. But that's also vyadhikaranameva, right? I mean, they are not samana. So vyadhikarana bahuvrihi. Okay. Harsha Mahoday. Sankhapanihi Vishnuhu Kurukshetre Pandavan Prerayati. Shankha Pano Yasya Saha. Shankha Panau Yasya Saha. Ramu Mahoday. Vishakantaha Shivaha Samudra Mantana Samaye Visham Girnavan. Visham Kande Yasya Saha. Visham Kanthe Yasya Saha. Girnavan ityukte? Drank. Samskrite. Pitavan. Pitavan. Rukmini Mahoday.
फाललोचनः फाले लोचनः यस्य सः शिवः ताण्डवं करोति। उत्तमं। फाले लोचनं यस्य सः, अत्र पूर्वपदं सप्तम्याम् अस्ति। सप्तम्यां भवति। रामनारायण महोदय। श्रीवत्स वक्षाः कृष्णः कौस्तुभं धरति। श्रीवत्स वक्षपदस्य सप्तमी आगतव्यम्। अत्र प्रातिपदिकं किं समस्तपदस्य? समस्तपदस्य श्रीवत्सवक्षाः, श्रीवत्सवक्ष इति वा? न वक्षस्, श्रीवत्स वक्ष इति सकारान्त पुल्लिङ्गपदमस्ति। अस्तु महोदय, किञ्चित् काठिन्यम् अस्ति एव। वक्षाः, श्रीवत्सवक्षा इति वा? अस्तु, वक्षाः। वक्षस् इति प्रातिपदिकम्। कृष्णः इत्यस्य विशेषणमस्ति, अतः एतदपि पुल्लिङ्गम् एकवचनं प्रथमविभक्तिरूपम्। श्रीवत्सं वक्षसि यस्य सः। श्रीवत्सः वक्षसि यस्य सः। That's fine. पुल्लिङ्गे नपुंसकलिङ्गे अभ्यासेन आगच्छति। श्रीवत्सः वक्षसि यस्य सः। अत्र श्रीवत्स वक्षस् इति प्रातिपदिकमस्ति। दर्शयामि। So if you do a normal search, it will say it is not found. So click here, and then it will give you the different possibilities with Sakarantam Padam. This is like Vedas. So Shrivatsavakshaha, Srivatsavakshasau, Srivatsavakshasaha. साधारणतया ह्रस्वं प्रथमान्तम् एकवचनं भवति, दीर्घं बहुवचनं भवति। अत्र तु अन्यथा अस्ति। वेधस्वत् अस्ति। श्रीवत्सः इत्यस्य अर्थः कः? महाविष्णोः वक्षसि यथा तत्र किमपि तद् मोल् रूपेण तद् प्रायः किं अङ्कः कः अस्ति? अङ्कः। श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम्। अवगतं वा सर्वेभ्यः? ईजी ओन्ली, रैट्? अनुवादे अर्थं किं? श्रीवत्स वक्षा कृष्ण कौस्तुभं धरति, अर्थं किं? श्रीवत्स वक्षः, so Vishnu or Krishna has this mark on his chest, vakshasi, chest on the chest. He has a mark called Shrivatsa. So that's why he is also called Shrivatsaha. महोदय, किञ्चित् तत्र प्रायः तद् साधु नास्ति, परन्तु क्लू रूपेण भासते। सर्वेषु उदाहरणेषु अपि शरीरस्य अङ्गं किमपि आगच्छति, हस्तं वा पाणि वा कण्ठं वा इति सर्वत्र अस्ति। प्रायः एकमेव उदाहरणे तादृशं नास्ति। न, वक्षसि अपि अङ्गमेव किल? न पूर्वस्मिन् स्लैड् अस्ति किल, तत्र प्रायः एकस्मिन् उदाहरणे एव नास्ति। प्रायः ध्वजे प्रायः ध्वजे। सत्यं सत्यम्। अतः एव अत्र लिखितमस्ति किं
उत्तरपदं सामान्यतः अवयववाचकम् इति अस्ति। शरीरस्य अवयवम् इति चिन्तयतु। अस्तु, व्यधिकरणसमासः बहुव्रीहिसमासः अभवत्। अन्यः प्रभेदः अस्ति तत्र। विशेष बहुव्रीहिसमासौ व्यधिकरणः एकमस्ति। सः पूर्वपदः इति अन्यः समासः प्रभेदः अस्ति। एतत् अद्य पश्यामः। एतदपि अति सुलभं प्रभेदम्। रामनारायण अनन्तरं रोहिणी महोदय, कृपया पठतु। सः पूर्वपद बहुव्रीहिः इति। सः पूर्वपद बहुव्रीहि सलक्ष्मणः रामः वनं गतवान्। पुनः एतत् पदं पठतु। सलक्ष्मणः रामः वनं गतवान्। सलक्ष्मणेन सह वर्धते इति सलक्ष्मणः सह लक्ष्मणः। लक्ष्मणेन सह वर्तते इति सलक्ष्मणः। So he who is along with Lakshmana, that Rama went to the forest. So Salakshmanaha Sahalakshmanaha dvau api sadhu eva. So both forms are seen, either just sa or saha. Both are correct in saha purvapada bahuvrihi. Rajashri Mahoday. सः पुत्रः पुरुषः मन्दिरं गच्छति। पुत्रेण सह वर्तते इति सपुत्रः अथवा सः पुत्रः। अर्थम् अवगतं वा? आं महोदय। सर्वेभ्यः अवगतं वा? वर्तते exists, present, is present, अस्ति, अस्ति चिन्तयतु। हर्ष महोदय। स सीतः रामः वनं गतवान्। सीतया सह वर्तते इति स सीतः सह सीतः। अत्र ससीतः किमर्थम् एवमस्ति? सीता सह ससीता किमर्थं ससीता इति नास्ति? आकारः ह्रस्वा। सत्यं सत्यम्। उत्तरपदस्य सीता इति आकारान्तं पदमस्ति, अतः तस्य ह्रस्वत्वम् आगच्छति। ससीत इति प्रातिपदिकं, ससीतः इति पुल्लिङ्गरूपम्। उत्तमम्। सीतया सह यः रामः अस्ति सः वनं गतवान्। अत्र किञ्चित् विग्रहवाक्यं भिन्नमस्ति। पूर्वविग्रहवाक्यस्य अपेक्षया किञ्चित् भिन्नमस्ति। किं भिन्नं? What are the various differences you see in the Vigraha Vakya? Order तु परिवर्तनमस्ति। शब्दक्रमस्य परिवर्तनमस्ति। शब्दक्रमस्य तद् नास्ति। एकं वदतु, एकः वदतु। प्रथमं रामनारायण महोदय वदतु। विग्रहवाक्ये पूर्व उत्तरपदयोः क्रमः भिन्नः इव भासते। सत्यं सत्यं।
स इति पूर्वपदं लक्ष्मण इति उत्तरपदं परन्तु विग्रहवाक्ये उत्तरपदं प्रथमम् आगच्छति पूर्वपदम् अनन्तरम् आगच्छति रामु महोदय किं वदति महोदय यत् तत् शब्दस्य विभक्तिः न सत्यं यद् तद् न दृश्यते अत्र यद् तद् नास्ति अनन्तरं तृतीया विभक्तौ एव अस्ति उत्तरपदं तृतीया विभक्तौ अस्ति उत्तमम् सर्वत्र उत्तरपदं तृतीया विभक्तौ अस्ति अनन्तरं पाटलवर्णे सः किम् इति अस्ति पदस्य किं रामनारायण महोदय सः इति Saha is taken from here only. Purvapada is Saha or Sa. They are the same. So Purvapadam evameva bhavati tishtati. Yadi Sa asti no chet Saha asti tadapi Saha eva vigrahavakye drishyate. Uttarapadam tritiya vibhaktau asti. Patalavarne kim asti? वर्तते इति पाटलवर्णे अस्ति वर्तते इति नूतनं किमपि वाक्य किमपि पार्ट इति अत्र योजनीयम् सो अस्ति न अस्ति इति अर्थावगमनम् अस्ति इति वक्तुं शक्यते सीतया सह अस्ति इति रामः. So for artha we can say that, but by convention it is taken as vartate iti. Oh, अस्तु. So astu asti bhavati इत्यादि पदाः न अर्थावगमनार्थं लिखतु चिन्तयतु परिष्यर्थं लेखनसमये शैली अस्ति. अस्तु एतदपि सुलभमेव समस्त अन्यपदयोः सम्बन्धः अस्ति वा अत्र किमपि कोऽपि सम्बन्धः अस्ति वा अत्रापि विशेषविशेषणभावः एव अस्ति उत्तमम् अनन्तरं द्वितीयप्रश्नस्य समाधानं विग्रहवाक्ये पूर्वोत्तरपदयोः विशेषविशेषणभावः नास्ति. उत्तमम्. कस्य क्रमः हर्ष महोदय भवती पठतु कृपया. लास्ट सेंटेंस अहं यू डिड दैट. धन्यवादः. रुक्मिणी महोदय. सः इत्येतत् तृतीयान्तेन समस्यते. सः अधिकं प्रथमान्तं सुबन्तं. प्रथमवाक्यस्य अर्थम् अवगतं वा? अवगतं महोदय. सर्वेभ्यः अवगतं वा? So this is from the Samasa book. Okay. Come prepare to go. Yeah. पठतु. सः प्रथमान्तं सुबन्तं समस्तपदे सः वा सा इति द्वौ साधुः. We saw both saha or sa and they are both correct. Agre. विग्रहवाक्ये पूर्वपदं सः वर्तते इति इत्यनेन युज्यते. उत्तरपदं तृतीयान्तं भवति यद् शब्दं न भवति. We discussed all three. सर्वेभ्यः अवगतं वा? अवगतं महोदय. सुलभमेव. सुलभम्, अत्यन्तं सुलभम्. समस्तपदं त्रिषु लिङ्गेषु त्रिषु वचनेषु च भवति. Okay. So Lakshmana no. सीतया सह लक्ष्मणेन सह चेत्
अग्रे अग्रे पश्यामः. Let's do simple things. Okay. Okay. अन्यपदस्य लिङ्गं वचनं च आश्रित्य. समस्तपदस्य लिङ्गं वचनम् अन्यपदस्य लिङ्गं वचनम् आश्रित्य. च आश्रित्य. Yeah. So Ramah so Salakshmanah. अस्तु अभ्यासान् कुर्मः. विग्रहवाक्यं लेखनीयं. रामनारायण महोदय. कुटुम्बेन सह सकुटुम्बः पुरुषः कुटुम्बेन सह वर्तते इति. सत्यं. कुटुम्बेन सह वर्तते इति. सकुटुम्बः नो चेत् सह कुटुम्बः. प्रशान्त महोदय. छात्रः सदोषं गृहकार्यं समर्पितवान्. समर्पितवती. प्रथमं मया छात्रः अत्र लिखितम्. So yeah. I need a proofreader. Anybody wants to volunteer? सदोषेन सह वर्तते इति. Sorry. सकुटुम्बः विग्रहवाक्यं किम् अस्ति? कुटुम्बेन सह दोषेन. Sorry. Yes. दोषेन सह वर्तते इति. उत्तमं. दोषेण सह वर्तते. रोहिणी महोदय. सत्सङ्गः छात्रः परीक्षास्थलं गतवान्. एतत् पदं पुनः पठतु. साशङ्कः छात्रः परीक्षास्थलं. वाट् इस् साशङ्कः? पदमस्ति महोदय. किञ्चित् कठिनमस्ति. अत्र क्लू ददामि. अत्र प्रथमं सन्धिकार्यं कर्तव्यम्. सः असङ्कः. रामनारायण महोदय एकक्षणं तिष्ठतु. वदतु. सः असङ्कः वा? न सा प्लस समथिंग एल्स. न जानामि महोदय. चिन्ता नास्ति. कोऽपि प्रयत्नं करोतु. रामनारायण महोदय. आशङ्केन सह छात्रः. स आशङ्का. अहं वदामि. स प्लस आशङ्का. आशङ्का इत्युक्ते सन्देहः. मनसि धैर्यं नास्ति, डौट् अस्ति, सन्देहः अस्ति. सो सा शङ्क इति प्रातिपदिकम्. उत्तरपदं किमस्ति? आकारान्तं स्त्रीलिङ्गम् अस्ति, अतः ह्रस्वत्वं करणीयं. साशङ्क. अन्यपदं किमस्ति? छात्रः अस्ति, अतः साशङ्कः. अवगतम्? आशङ्कया सह वा? आशङ्कया सह. सत्यम्. आशङ्कया सह. उत्तमम्. वित् आशङ्का, वित् ट्रेपिडेशन्, वित् डौट् इत्यर्थः. Mahodaya, usually Shanka is doubt. Ashanka is, I thought, without Shanka. Yeah. सत्यम्. न आशङ्का इत्युक्ते किम्? Without doubt. आशङ्का. अतः
छात्रः सम्यक् पठितवान् तस्य किमपि सन्देहः नास्ति इत्येव अर्थः किल तत्र No, no, no. Ashanka is, Doubt certainty. that's what I thought. Yeah. Ashanka, bhayam. Ashanka ityukte bhayam Bhayam. किल? Trasaha, yeah. No, Mahodaya, I got confused because normally we use Shanka. I was wondering Ashanka. Is that, ममापि प्रश्नः वर्तते is that alpa prana or maha prana? Alpa prana eva. Shanka asti. Pashyamah. तत्रैव शङ्का वर्तते शङ्का वर्तते शङ्का इत्यस्य समानमेव अर्थमस्ति अनसर्टेनिटी ड्रौट् शङ्का आशङ्का समानम् अर्थे तत्रैव शङ्का अत्रापि पश्यतु शङ्का इत्यस्यापि अर्थः त्रासः आशङ्का इत्यस्यापि त्रासः एव दीयते अन्यर्थः तु भवति So he went with doubts or with fear to the examination hall. अस्तु वा राजश्री महोदय? आम् महोदय। भवती करोतु। सः भर्तृका महिला पर्यटनं करोति। भर्तुः भर्ता भ्रात्रा भर्त्रा तृतीया विभक्ति Bharta is Pratama, so Bhartara will be Tritiya, right? सत्यं भर्त्रा इति तृतीया विभक्ति सत्यं Bhartara saha वर्तते इति सः भर्तृका महिला सत्यं सत्यम् अत्र क प्रत्ययस्य योजनमस्ति किमर्थम् ऋकारान्त शब्दः उत्तरपदस्य ऋकारान्तम् अस्ति प्रातिपदिकम् अतः क प्रत्ययः योजनीयम् so I'm trying to mix what we learned before with this भर्त्रा सह वर्तते इति हर्ष महोदय सबान्धवाः जनाः काशीं गच्छन्ति बान्धवाः सो बान्धवैः सह वर्तन्ते इति वर्तन्ते उत्तमम् बान्धवैः सह वर्तन्ते इति उत्तमम् अत्यन्तं सुलभं समासः अस्ति किल अत्यन्तं सुलभः समासः प्रश्नाः संदेहाः सन्ति वा महोदय तत्र अधिकतया सन्धिकार्यं दृश्यते महोदय तत्रापि सहोदरः सोदरः अधिकतया तत्र सोमः अधिकतया तत्र सन्धिकार्यं दृश्यते सत्यं सत्यं सहोदरः उत्तमम् उदाहरणं सहोदरः इत्युक्ते सहोदरेण सह born from same stomach satyam so one more thing in all the samasta padas here sometimes I have saha and some other times I have sa just sa so you can mix and match so saha bhartruka sa bhartruka iti sadhu eva so wherever you see just sa you can substitute saha and vice versa astu astu kinchit let's put into use what we learned कस्य क्रमः अस्ति रुक्मिणी महोदय पठतु शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं
विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। अत्र एतावत् पर्यन्तं वयं पठितवन्तः समासः कुत्र कुत्र अस्ति. Only the ones we learned. There are many other types of samasas also. भुजगशयनं पद्मनाभं. Let's start from the first pada, Shantakaram. तत्र बहुव्रीहि समासः अस्ति वा? अस्ति महोदय। किं विग्रहवाक्यं किं तत्र? शान्तम् आकारं यस्य सः। उत्तमं। शान्तम् आकारं यस्य सः। रोहिणी महोदय, द्वितीयपदे अस्ति वा? भुजगशयनं भुजगेन शयनं भुजगेन शयनं करोति इति न, तत्र किञ्चित् चिन्तयतु। तत्र एकः पश्यतु, वन्दे इति क्रियापदमस्ति किल? अन्यं पदं तस्य विभक्तिः का विभक्तिः? द्वितीया विभक्ति. सो शान्तकारम् इस् शान्तम् आकारं यस्य सः तं. भुजगशयनम्. So if you want, you can do shayanaha and then add tam. भुजगः भुजगं शयनं भुजगः भुजगः शयनं यस्य सः तम्. अत्र किञ्चित् भिन्नत्वम् अस्ति. कोऽपि भुजगे शयनं न अस्ति आगच्छति वा? भुजगे शयनं करोति इति भुजगशयनः, तत्तु भिन्नसमासः. व्यधिकरणे न आगच्छति वा? भुजगे शयनं यस्य सः न वा? Bhujage shayati, right? Bhujage shayanam na. So he does not have a separate bed on the bhujaga. Bhujaga itself is the shayana. Parantu Swami Dayananda Saraswati uchyate coiled bed. Coiled bed. First coiled bed. Coiled spring bed. Atra kinchit वदतु रामनारायण महोदय. न तत्र पूर्व उत्तरपदयोः विभक्तिः समानं न दृश्यते. आम् सत्यं. तदेव अहं तस्य विषये एव वक्तुम् इच्छामि किञ्चित्. सिंहवाहनः. सिंहवाहना. ओके फाइन. सिंहवाहना दुर्गा. चिन्ता नास्ति. सेम् थिंग. विग्रहवाक्यं किम्? सिंहं वाहनं सिंहः वाहनः यस्याः सा. सिंहः वाहनः वाहनं इति नपुंसकलिङ्गं पदमस्ति. यस्याः सा. अत्र अपि भिन्नत्वम् अस्ति. अत्रापि भिन्नत्वम् अस्ति. कथं? हाउ डू वी reconcile this?
नपुंसकलिङ्गस्य प्रथमा विभक्ति Second one should be Simham Vahanam. Yes, yes, sir. सिंहं न सिंहः एव सिंहम् इत्युक्ते it will be in द्वितीया विभक्ति, right? We are saying the male lion Simhaha is the Vahana for somebody. वदतु रामनारायण महोदय. वनं वने वनानि तदृशं ततः तत्र नपुंसकलिङ्गस्य समानविभक्ति अधुना मया अवगतं नपुंसकलिङ्गे यथा आगच्छति चेत् विभक्ति तु समानमेव दृश्यते किल Not exactly. So अत्र किं भवति इत्युक्ते यत्र विशेषणभावः अस्ति साधारणतया many of the times, majority of the times vibhakti vachana lingam they match. Very few cases where you cannot make the vishesham match with the visheshanam. Vahanam cannot be in pullinga or strilinga. There it is acceptable to have different lingas. Even then it will be vishesha visheshana bhava. So this is an exception. So Rukmini Mahodaya, when you ask me about Yadhikarana, is this always true? I honestly don't know. I'm scared to say always true in Sanskritam. There will always be an exception. So sadharanataya iti swikarotu. Astu Ramnarayan Mahodaya. Dhanyavadaha. Mahodaya, can you repeat it again what you said now? Vadami. So atra bhujagaha iti pullinga shabdam shayanam napumsakalingam evameva simhaha pullingam vahanam napumsakalingam. So we are saying these are visheshana vishesha, but for a visheshanam vishesha bhava, the lingam vachanam vibhakti, all of them have to match. What I am saying is there are exceptions where that rule does not apply. Mushika vahanaha Ganeshaha. Mushikaha vahanam yasya saha. So in some rare exceptional cases, the linga might not match, but they still have the vishesha visheshana bhava. That's what I said. So this is still Vyadhikarana Bahuvrihi Eva? Why Samanadhikarana? Samanadhikarana. This is not in Prathami Vibhakti, right? This is in Prathama only. So it's still Vyadhikarana. Samanadhikarana. Samanadhikarana. Yeah. Okay. But we can't call it Samanadhikarana because it's not Samanam. Technically, literally true, parantu samanadhikarana bahurihi eva asti, because these are the exceptional situations. So vahana will not have a pullinga rupam or strilinga rupam, same way shayana. So in those cases, there is an exception to make a vishesha visheshana bhava between those padas. Okay. Rajashri Mahodaya, avagatam va? Mahodaya. But Mahodaya, this Bhujaga Shayanam, can't we say Bhujage Shayanam and now you did Vyadhikaranam, Saptami and Prathama, can't we say that? No, because Shayanam is a bed. Bhujage Shayanam means there is a bed on top of the Bhujaga. Bhujage means what? On the Bhujaga, Shayanam bed. Avagatam va? Okay, the Bhujaga itself is the Shayanam. Bhujaga itself is the Shayanam. Astu. Padmanabham kaha kartum ichchati tritiya padasya vigraha vakyam. Rajashri Mahodaya bhavati karotu. Padmam Nabhau. Yasya Saha. Anantaram? Yasya Saha Tam Tam. Tam. Suresham tu anya samasaha.
Surana. Mahodaya, Hmm. this Padmanabham will be what we did now, Vyadikarana Samasa. Satyam. Vyadhikarana samasa. Padmam nabhau yasya saha Padmanabhaha tam Padmanabham. Astu. Suresham, it is not one of the Bahuvrihi. Vishwadhara na Gagana. Harsha Mahode, Shubhangam. Shubhangam. Subha. Shubha. No, Shubham. Ange. Yasya saha tam. Why Ange? It's not, this is not only Vyadhikarana, it can be any of the Okay. Bahuvri. Okay, so Subhasya Angam Yasya Saha Tam. No, Shubham Angam Yasya Saha. Oh, okay. Samadhi. Samana. Samadhikaran. Shubham Angam Yasya Saha Tam. Tam. Kamala Nayanam. Who wants to do Kamala Nayanam? Those who has not done it. Kamala Nayanam, Yasya Saha. परन्तु अत्र नयनम् एकमेव नयनम् अस्ति वा नयनद्वयम् अस्ति वा द्वे अस्ति. सो कमलानि कमलानि बहुवचनं द्विवचनं किम् कमले कमले नयने अत्र उपमानपूर्वपदबहुव्रीहि अस्ति we'll cover this in the next class. This is not a good example. तावदेव. So those are the Bahuvrihi Samasas that we have covered so far in this shloka. If you find something else, please message the group. Avagatam sarvebhyah. Rukmini Mahodaya Mangala Shlokam Karotu Samapayamah. Sarve mute madhye bhav. Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavasishyate Sarve Bhavantu Sukhinah Sarve Santu Niramayah Sarve Bhadrani Pashyantu Ma Kaschid Dukkhabhag Bhavet. Om Shanti Shanti Shantihi. धन्यवादः धन्यवादः महोदय.